एकोनत्रिंशम् सम्भाषणम् पूजा लते लते किम् करोति भवती आगच्छतु आगच्छतु कः विशेषः नूतनवस्त्रम् धृतवती भवती मम गृहे श्वः पूजा अस्ति भवती आगच्छतु भोजनार्थम् आगच्छतु अहमपि कार्ये साहाय्यम करोमि वस्तूनि कुतः आनयति मधुराणि आपणतः आनयामि पुष्पाणि फलानि च मम आर्यपुत्रः विपणितः आनयति बान्धवाः कदलीपत्राणि ग्रामतः प्रेषयन्ति पूजावस्तूनि अर्चकः गृहतः एव आनयति तिष्ठतु नलिकातः जलं स्रवति आगच्छामि भवत्याः गृहे जवनिकाः वा कुतः भोः मम पतिः प्रयागं गतवान् आसीत् ततः जवनिकाः भवतु अहम् किं कार्यं करोमि

विद्यालयतः आगच्छति विलम्बः अभवत् गच्छामि